नमः आधार निरोधाका पुष्पः सत्प्रजागरः ऊर्ध्वः सदाचार प्राणलक्षणः प्रमाणं प्राणनिलय प्राणधत्प्राणजीवनः तन्नो तत्त्वविदेकाः जन्मो मृत्युराजः भूर्भुवः स्वस्तरस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञवृद्ध्यज्ञकृत्यग्नि यज्ञमुक्त्यज्ञसाधनः यज्ञाप्तवृद्ध्यज्ञकुभ्यमन्नमन्नादयैव च आत्मयोनिस्वयं जातो वैखानः सामगायनः देवकीनन्दनस्रष्टा क्षितीशः पापनाशनः शङ्करुन्नन्दकी चक्री शाङ्करन्वागदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः श्रीसर्वप्रहरणायुध ॐ नम इति वनमाली गरीशाङ्की शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गरीशाङ्की शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गरीशाङ्की शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु श्रीवासुदेवोऽभिरक्षतु ॐ नम इति हरिः ओम् विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्तानुर्भूतादिर्विद्यव्ययः संभवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वरः अनादिर्नरो दाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्पष्टा स्तविष्टस्तविरोर्ध्वः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रदग्धनः प्रभूतस्त्रितबुद्धाम पवित्रं मङ्गलं परम् ईशानः प्राणः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनन्तमो दुरादर्शः कृतज्ञः कृतात्मवान् सुरेशरणं शर्म विश्ववेदा प्रजापतिः अहस्रं वत्सरो ज्ञानः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरक्षः विशाखमिरमेयात्मा सर्वयोगविनिष्कृतः वसुर्वसुमनः सत्यः समात्मा संविदः समः अमोघपुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिश्रुतिश्रवाः अमृतः शाश्वतस्थानुर्वरारोहो महातपाः सर्वगः सर्वविद्वानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदविक्रमिः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृतः चतुरात्मा चतुर्भावः चतुर्भुजः ब्राजिष्णुर्भोजनं भोक्ता सजिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनप्रांशुरमोघः सुचिरोर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशरपुः श्रीमानमेयात्मा महाधृदृक् महेश्वासो महीभट्टः श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरिचित्तमनोहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतः पद्मनाभः प्रजापतिः अमृत्युः सर्वहृत्सिंहः सन्दाता सन्धिमः स्थिरः अजो दुर्मर्शनः शास्ता विश्रुतात्मा सुरारिः गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारतीः अग्रणी ब्राह्मणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमत्तनः
सम्वर्तको वह्निरनिरोधरणीधरः सुप्रसाद प्रसन्नात्मा विश्वबुद्धिभुः सत्कर्ता सत्कृतः साधुर्जन्मनारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टशिष्टकृच्युचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धितः सिद्धिसाधनः वृषाहि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्गरो वाग्निर्महेन्द्रो वसुतो वसुः ऐकरूपो बृहद्रूपः शिविविष्टप्रकाशनः ओजस्तेजो धृतिधर प्रकाशात्मा प्रतापनः बुद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतां शुद्धवो भानुश्शशिबिन्दुः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नादः पवनः पावनो नरः कामकृत्कान्तः कामप्रदः प्रभुः युगादिकृत्युगावर्तो नैकमायो महाशयः अदृश्यो व्यक्तरूपस्य सहस्रजिदनन्तजित् इष्टो विशिष्टशिष्टेष्ट शिखण्डीन वृषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतप्रतितः प्राणदो वासवानुतः अपाम्निधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्दस्कन्ददयो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौर्यजनेश्वरः अनुकूलशतावर्तः पद्मी पद्मनिरीक्षणः पद्मनाभो रविन्दाक्ष पद्मगर्भः शरीरभृत् महद्निर्वृद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलशलभो भीमः समयज्ञो हविर्हरिः सर्वलक्ष्मणो लक्ष्मीवान् समितुञ्जयः विच्चरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो मेघवानमिताशनः उद्भवक्षोभनो देव श्रीगर्भः परमेश्वरः कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानयो ध्रुवः परद्धि परमस्पष्ट तुष्ट पुष्ट शुभेक्षणः रामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणद प्रणवप्रभुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावनस्तानः प्रमाणं बीजमव्ययम् अर्थो नर्थो महाकोशो महाभोगो महागणः अनिर्विण्णश्च विष्टो भूर्धर्मयूको महामकः नक्षत्री क्षमः क्षामः समीहनः यज्ञयुज्यो मयुज्यश्च कृतस्तत्त्वं सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुवृतः सुमुखः सूक्ष्मः सुघोषः सुपदः सुहृत् मनोहरोजितक्रोधो वीरबाहुर्विदारणः स्वपदस्वपदो व्यापी नैकात्मा नैककर्मकृत् वत्सलो वत्सी रत्नगर्भो धनीश्वरः धर्मकृद्धर्मी सदक्षरमसक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः तपस्विने विसत्त्वस्तः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतकृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोऽमृतमः सोमः पुरुषित्पुरुषोत्तमः विनयो जय सत्यसङ्गो दाशार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो निजरनन्तात्मा महोदतिशयोऽन्तकः अजो महार्घस्वाभाव्योजिता मित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः विपदस्त्रिदशाध्यक्षो महाशृङ्गकृतान्तकृत् महावराह गोविन्द सुषेण कनकाङ्गदी पुरुषो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदाश्वाङ्गोजित कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वाखण्ड फलशुद्धारुणो द्रविणप्रदः दिवस्पृक्सर्वदृग्व्यासो वाचस्पतिरयो निजः साम निर्वाणं भेषजं विशक सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिपरायणम्
शुभांगशान्तिदस्पष्टा कुमुदः कुमलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षिप्ताक्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमतांवरः श्रीधर श्रीश श्रीनिवास श्रीनिधि श्रीनिभावनः श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रयाश्रयः स्वच्छ स्वङ्गश्रानन्दो नन्दिर्ज्योतिर्गणेश्वरः विदितात्मा विधेयात्मा सत्येति संशयः उदीतः सर्वदश्चक्षुरनीशः शाश्वतस्यः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रचलित प्रत्युम्नो मितविक्रमः कालनेमिनियावीरशौरशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवः केशिहा हरिः कामदेव कामपालः कामी कान्तकृतागमः अनिर्देशपुर्विष्णुर्वीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्म विवर्तनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मक्षो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णं पूरयिता पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेखा वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुनाहविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासुनिलयो नरः दर्पः दर्पदो तृप्तो दुर्धरोतापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिश्शताननः एकोनैकस्तवक्तव्यं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्द्राङ्गदिः वीरः विषमः शून्यो घृताशीलचरश्चलः अमानीमानदो मान्यो लोकस्वामी त्रिलोकधृत् सुमेधा मेधतो धन्य सत्यमेधादरानः तेजो शिशो धृतिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो यज्ञो नैकशृङ्गोदराग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविवेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा शुभाङ्गो लोकसारङ्गस्तुतन्तुस्तन्तु वर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः खड्गो वाजसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्वभागेश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दप्रजन्य पावनो निलः अमृताशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुमृतः सिद्धः शत्रुजिच्छत्रुतापनः यक्रोधो दुम्बरो श्वत्ता चाणूरान्ध्रनिषूदनः सहस्राद्यः सप्तजिह्वः सप्तैधा सप्तवाहनः अमूर्तिरनघोचिन्त्यो भयकृद्भयनाशनः अनिर्भृहस्तशत्रूढो गुणमद्निर्गुणो महान् अतस्मदतस्वास्य प्राग्वंशोपंशवर्धनः मानकृत्कथितो योगी योगीशः सर्वकामदः आश्रमश्रवणः श्यामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमैकादमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्राय प्रियारोहः प्रियकृत्प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरचिर्भुतबुद्विभुः रविर्विलोचनः सूर्यः सवितारविलोचनः अनन्तवृतबुद्भोक्ता सुखदो नैकतोऽग्रतः अनिर्विन्दस्तदा मत्शी लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिलव्ययः स्वस्ति न स्वस्ति कृत्स्वस्ति स्वस्ति भुक्स्वस्ति लक्ष्मणः कालप्रकुण्डली चक्री विक्रम योजित शासनः शब्दातिकः शब्दसः शिशिरः शर्वरीकरः अक्रूरप्येशलो दक्षो दक्षिणाक्षम्याम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुष्स्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः चतुरश्लोकधीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो
लक्ष्मी सुविरोरुचाग्रहः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो दाता पुष्पहास प्रजागरः पूर्वगः सप्तधाचार प्राणधत् प्रणवप्रणः प्रमाणं प्राणनिलय प्राणधृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिकः भूर्भुवस्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत्यज्ञभृत्यज्ञी यज्ञभुक्त्यज्ञसाधनः यज्ञान्तकृत्यज्ञगुह्यमन्नमन्नाद एव च आत्मयोनिः स्वयं जातो वैकानः सामगायनः देवकीनन्दनः स्रष्टा क्षितीशः पापनाशनः शङ्खवृत्मन्त्रकी चक्री शाङ्गधन्वागहारः ताम्रपाणिरक्षोभ्यः सर्वप्रहरणायुधः श्री सर्वप्रहरणायुध ॐ नमः इति पायसान्नं गूढानन्दमुग्धान्नं शुद्धमोदनं दधिक्षीराज्यसंयुक्तं नानाशाकफलान्वितम् अपूपान् विविधान् स्वादून् चारिपिष्टोपपाचितान् ऋतुकान् गुणसम्मिश्रान् सजीरकमरीचिकान् अन्नं चतुर्विधं ज्ञेयं क्षीरान्नं घृतशर्करं पञ्चता षड्रसोपेतं गृहाण मधुसूदना या प्रीतिर्विदुरार्पिते मुररिपो कुञ्जर्पिते यादृशे या गोवर्धनमूर्ध्या च पृथिके तन्ये यशोदार्पिते गोत्र చెప్పుకోండి कौशिकभरद्वाज समर्पिते शबरीकादते धरे योषितां या प्रीतिर्मुनिपत्नी भक्तिरजते यत्रापिता तां गुरु ॐ ॐ ॐ ॐ नमो नारायणाय महानैवेद्यं समर्पयामि जय श्री लक्ष्मी नारायणाय नमः अखिलांडकोटि ब्रह्मांड नायक जय श्री लक्ष्मी अलमेरमंगा समेत श्री श्रीनिवासः जय श्री लक्ष्मी पद्मावती समेत श्री वेंकटेश्वरः ओम जय श्री लक्ष्मी सत्यनारायण स्वामिने नमः ओम जय श्री धान्य लक्ष्मी समेत श्री लक्ष्मी सत्यनारायण स्वामिने नमः नैवेद्यं समर्पयामि महानैवेद्यं समर्पयामि तुलसी है नेट में फोनले फोटो इधर पास ओम नैवेद्यानन्तरं मध्ये पानीयं समर्पयामि పెట్టు ఇస్తున్నాం కదా పెట్టు The Bluetooth device is ready to pair. The Bluetooth device is connected successfully.
विश्वेश्वर परमादि गति शांति शंखी चक्रे धनंजये श्रीमान नारायणो विष्णुर्वासुदेवो विरक्षतो परमादि गति शांति शंखी चक्रे धनंजये श्रीमान नारायणो विष्णुर्वासुदेवो विरक्षतो परमादि गति शांति शंखी चक्रे धनंजये श्रीमान नारायणो विष्णुर्वासुदेवो विरक्षतो वासुदेवो विरक्षतो ओम नमः इति श्रीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितं जयं श्रुणुयात् नित्यं यस्यापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुच्चेहमानवः वेदान्तको ब्राह्मणस्य क्षत्रियो विजयी भवेत् परशोधनमरुदस्य शूद्रत्वमाप्नुयात् धर्माभिप्राप्नुयात् धर्मभक्ताभिप्राप्नुयात् कामानवाप्नुयात् कामी प्रजाभिप्राप्नुयात् प्रजाम् भक्तिमान् यस्य सुविस्तरमानसः सहस्रं वासुदेवस्य नाम्ना एतत् प्रकीर्तयेत् यः प्राप्नोति विपुलं याति प्राधान्यमेव च अदरां श्रियमाप्नोति श्रेयः प्राप्नोत्यनन्तमम् न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवद्योगोऽर्जुतिमान् बलरूपगुणान्वितः रोगाद् मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान् मुच्येत भीतस्तु मुच्येतापन्नः दुर्गानितराशु पुरुषः पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्युजराव्याधिभयं नैवोपजायते इमं स्तवमनुज्ञानश्रद्धा भक्तिसमन्वितः युज्येतात्मनसकशान्ति श्रीकृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति लोकवृन्दानां भक्तानां पुरुषोत्तमे यौ च चन्द्रार्कनक्षत्राकं दिशो भूर्महोदरिः वासुदेवस्य वीरेण विदुतानि महात्मनः ससुरासुरगन्धर्वं सयक्षोरगराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्याहो क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचारं प्रथमं परिकल्प्यते आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवाः महाभूतानि वासवः जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा साङ्ख्यं विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् एको विश्वर्महद्भूतं पृथग्भूतान्यनेकशः त्रीलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुवङ्गयः इमं सर्वं भगवतो विष्णोर्व्यासेन कीर्तितम् पठेदेश्वेत् पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभुमव्ययम् भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् न ते यान्ति पराभवम् ॐ नमः इति अर्जुन उवाच पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तम भक्तानामनुरक्तानां दाता भवजनार्दन श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः
सहस्रकम् पठ्यते पंडिते नित्यं श्रोतुमिच्छाम्यहं प्रभो। ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम वरानने। ब्रह्मोवाच नमो अनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशोर्वाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। सहस्रकोटियुगधारिणे नमो नमः। संजय उवाच यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवानीतिर्मः। श्रीभगवानुवाच अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। आर्ता विषण्णादिविलाश्च वीताः भूतेष्वव्यादिषु वर्तमानाः सङ्कीर्त्य नारायण शब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्तु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तुते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च शून्यानि चातिरक्षाणि क्षमस्वपूर्णोत्तमम्। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष महाप्रभो। नमस्तेऽस्तु महामाये श्रीपीठे सरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तुते। नमस्ते गरुडारूढे कोलासुरभयङ्करे सर्वपापहरे देवी महालक्ष्मी नमोऽस्तुते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करे सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तुते। सिद्धिबुद्धिप्रदे देवी मुक्तिमुक्तिप्रदायिनी मंत्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तुते। आद्यन्तरहिते देवी आदिशक्ति महेश्वरी योगज्ञे योगसम्भूते महालक्ष्मी नमोऽस्तुते। स्थूलसूक्ष्ममहारौद्रे महाशक्ति महोदये महापापहरे देवी महालक्ष्मी नमोऽस्तुते। पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्माता महालक्ष्मी नमोऽस्तुते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्स्थिते जगन्माता महालक्ष्मी नमोऽस्तुते। महालक्ष्म्याष्टकं स्तोत्रं यः पठेत् भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठेत् नित्यं महापापविनाशनं विकालं यः पठेत् नित्यं धनधान्यसमन्वितः त्रिकालं यः पठेत् नित्यं महाशत्रुविनाशनं महालक्ष्मीर्पठेत् नित्यं प्रसन्नवरदा शुभा। कल्याणरूपाय कलौ जनानां कल्याणदात्रे करुणासुताब्धे कम्पादिदिव्यायुधसत्कराय वातालयाधीश नमो नमस्ते। नारायण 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 नारायणेत्यादि महद्विरुच्चै भक्तै सदा पूर्णमहालयाय स्वतीर्थगङ्गोपमवारिमग्न निवर्तितादीशरुते नमस्ते। नारायण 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 नारायण। ब्राह्मे मूर्ते परिदत्तभक्तै सन्तुष्ट सर्वोत्तम विश्वरूप स्वतैल संसेवकरोगहस्ते वातालयाधीश नमो नमस्ते। नारायण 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 नारायण।
बालान् स्वकीर्णान् तव सन्निधाने दिव्यान्नदातात् परिपालयद्भिः सदा पठद्भिश्च पुराणरत्नं संसेविदायास्तु नमो हरे ते नारायण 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 नित्यान्नदात्रे च महीसुरेभ्यः नित्यं दिविष्टै निशपूजिताय मात्रा च पित्रा च ततोवतेन सम्पूजितायास्तु नमो नमस्ते नारायण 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 अनन्तरामाख्यमहि प्रणीतं स्तोत्रं पठेद्यस्तु नरस्त्रिकालं वातालयेभ्यस्य कृपावलेन लभेत सर्वाणि च मङ्गलानि नारायण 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 गुरुवासपुरीश पञ्चकाव्यं स्तुतिरत्नं पठतां सुमङ्गलं स्वातु हृदि चापि विचेतु हरिस्वयन्तु प्रतिनादायुधतुल्यदेहकान्तिः विक्रेतु कामा किल गोपकन्यः मुरारिपादार्पितचित्तवृत्तिः दध्यादिकं मोहवशालदोचतु गोविन्द दामोदर माधवेति नमामि नारायण पादपङ्कजं करोमि नारायण पूजनं सदा वदामि नारायण नाम निर्मलं स्मरामि नारायण तत्त्वमव्ययम् कायेन वाचा मनसेन्द्रिये वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव हरे नमः हरे नमः हरे नमः श्री गुरुवायूरप्पा शरणं नारायण अखिल भगवान् नमस्ते स्वस्ति प्रजाभ्यां परिपालयन्तां न्यायेन मार्गेण महीं महिषाः गोब्राह्मणेभ्यो शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु श्रीयकान्ताय कल्याणजयेन्द्रयेर्तिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् लक्ष्मीतविभ्रमालोकशुभ्रो विभ्रमचक्षुषे चक्षुषे सर्वलोकानां वेङ्कटेशाय मङ्गलम् श्रीवेङ्कटाद्रिशृङ्गाङ्ग्रमङ्गलाभरणाङ्ग्रये मङ्गलानां निवासाय श्रीनिवासाय मङ्गलम् सर्वावयवसौन्दर्यसम्पदा सर्वचेतसां सदा सन्नोहनायास्तु वेङ्कटेशाय मङ्गलम् नित्याय निरवध्याय सत्यानन्दचिदात्मने सर्वान्तरात्मने श्रीमद्वेङ्कटेशाय मङ्गलम्
हतः सर्वविजय सर्वशक्तये सर्वशेषणे सुलभाय सुशीलाय वेङ्कटेशाय मङ्गलम् परस्मै ब्रह्मणे पूर्णकामाय परमात्मने त्रयञ्जे परतत्त्वाय वेङ्कटेशाय मङ्गलम् आकारतत्त्वमिश्रान्तमात्मनामनुगत्यताम् अतुत्यवतरूपाय वेङ्कटेशाय मङ्गलम् रायस्वचरणो पुंसां शरण्यत्वेन पाणिना कृपया दिशते श्रीमद्वेङ्कटेशाय मङ्गलम् दयामृततरङ्गिन्यास्तरङ्गैर्वशीतरैः अपाङ्गैर्विञ्जते विश्वं वेङ्कटेशाय मङ्गलम् तद्भूचाम्बरहेतीनां सुजमामहमूर्तये सर्वार्तिशमनायास्तु वेङ्कटेशाय मङ्गलम् श्रीवैकुण्ठविरक्ताय स्वामि पुष्करिणीतटे रमया रममाणाय वेङ्कटेशाय मङ्गलम् श्रीवैकुण्ठविरक्ताय स्वामि पुष्करिणीतटे रमया रममाणाय वेङ्कटेशाय मङ्गलम् श्रीमत्सुन्दरयामातृमुनिमानसमाधिने सर्वलोकनिवासाय श्रीनिवासाय मङ्गलम् श्रीमत्सुन्दरयामातृमुनिमानसमाधिने सर्वलोकनिवासाय श्रीनिवासाय मङ्गलम् नमः श्रीवेङ्कटेशाय शुद्धज्ञानस्वरूपिणे वासुदेवाय शान्ताय श्रीनिवासाय मङ्गलम् नमः श्रीवेङ्कटेशाय शुद्धज्ञानस्वरूपिणे वासुदेवाय शान्ताय श्रीनिवासाय मङ्गलम् मङ्गलाचारणपरैर्मदाचार्यपुरोगमैः सर्वैश्च पूर्वैराचार्यैः तत्सदायास्तु मङ्गलम् त्वमेव माता चरिता त्वमेव त्रिमन्त्रसनका त्वमेव त्वमेव विद्याद्राणं त्वमेव त्वमेव सर्वमदेव देव श्रीकृष्णो रक्षतनो जगत्रेवः श्रीकृष्णं नमस्याम्यहं श्रीकृष्णे तिष्ठतिवस्त्रोदिनेताः श्रीकृष्णाय नमः श्रीकृष्णे देवसंजितं जगदितः श्रीकृष्णस्तदा सौम्यः श्रीकृष्णे तिष्ठतिरमेततिं हे श्रीकृष्ण रक्षस्मः नमामि नारायणपादं कृतं कृतं नारायणभुजं ददा तदा नारायणनामं सर्वं स्नातं वादेव देवस्य श्रीपद्मासमुनिडवारे स्नात्माक्षरे मुरारे अनन्तवैकुण्ठं कृष्णा गोविन्दामोदरमादिति गोविन्द आदौ देवी देवजनं गोपिग्रहवर्धनं महासुगनिधितामरं संरक्षेदं परवादिमुक्ति स्थापनं वाग्देवी रक्षितरं मनोनवरतां जय श्री महागणाधिपते नमः। गरुडिनी कळुस्ताము गरुडमकरवेदनि ओम श्रीमते रामानुजाय नमः श्रीमते निगमान्तदेशिकाय नमः गरुडदण्डकः श्रीमान् वेङ्कटनाथार्यः कवितार्किकेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि नमः पन्नगनद्धाय वैकुण्ठवशवर्तिने स्मृतिसिन्धुसदोत्ताय मन्दराय गरुत्मते गरुडमखिलवेदनीडाधिरूढं द्विषत्पीडिनोत्कण्ठिताकुण्ठवैकुण्ठभीतिकृतन्दमेडे स्वनिडागतिप्रीतरुद्र सुकीर्तिस्तनामोघगाढोघगूढस्फुरत्कण्ठकव्रतवेदव्यता निष्पार्यमाणस्फटावाटिकारत्नरोचश्चटाराजिनीराजितं कान्तिकल्लोलिनीराजितं जय गरुडसुवर्णदर्वीकराहार देवादिपाहार हरिं दिवौकस्पतिक्षिप्तदम्बोळिधार किणाकल्पकल्पान्तवातूलकल्पोदयानल्प वीराय तोद्गच्छमत्कार दैत्यारि यत्रध्वजारोह निर्धारि तोत्कर्ष संकर्षणात्मन् गरुत्मन् मरुत्पञ्चकाधीशत्यादिमूर्ते कश्चित् नमस्ते नमस्ते पुनस्ते नमः नमैदमजहस्य पर्याय पक्षाननास्वाननोद्वेलपाठो दिवीची चपेटा हतागाधपाताळभाङ्कार संकृद्धनागेन्द्र पीडास्फुटे भाव भस्मन्नकश्रेणये चण्डतुण्डाय नित्युभुजङ्गब्रुवे वज्रिणे दंष्ट्राय तुभ्यम् अध्यात्मविद्या विधेया भवेदाश्च पापा दयेताश्च मे मनोरनगतपक्षिवक्त्रस्फुरत्तावकश्चित्रभानुप्रिया शेखरस्त्रायतां नस्त्रिवर्गापवर्गप्रसूतिपरव्योमधामन् परद्वेषिर्द्वर्पज्वलाद्भारकिल्यप्रतिज्ञावतीर्णस्थिरान्तत्वबुद्धिं परां भक्तिधेनुं जगन्मूलकुन्दे मुकुन्दे महानन्ददोद्रीं मुदाकामहीनान्तका षट्त्रिंशद्गणजरणो नरा परिपाटिनवीनकुम्भगणः विष्णुरथदण्डकोऽयं विघटयतु विपक्षवाहिनीव्यूहं विचित्रसिद्धिदस्सोऽयं वेङ्कटेश विपश्चिता गरुडध्वजतोषाय गीतो गरुडदण्डकः कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।
అక్కడ కూడా ఉన్నాయి బాగా చాలా మంది. We will use all the flowers. We will use all the flowers that are there. మనం చిన్న ట్రేలో ఫుల్ క్లాస్ తీసుకుంటాం. ఇది కాదు. ఫస్ట్ తీసుకున్నాం ఫ్లవర్స్ When you are getting ready, ఎక్కువ స్పేస్ ఉంది కదా దాంట్లో. ॐ हरिः ॐ तक्षम्रो रावणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः पूर्वं जिगातु भेषजं तन्नो अस्तु द्विपदे शं चतुष्पदे ॐ शान्ति शान्ति शान्तिः ॐ हरिः ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् भूमिं विश्वतो वृत्वा अत्युत्तिष्ठदशाङ्गुलं पुरुष एवेदाङ्गं सर्वं यद्भूतं यश्च भव्यम् उतामृतत्तस्त्वेषानः यदन्नेनातिरोहति एतावानस्य महिमात् अतोऽध्यायागश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयपुरुषः पादोऽस्येह भवात् पुनः ततो विश्वज्ञग्रामत् शासनानशने अभि तस्माद् विराड जायत विराजो अधिपूरुषः सजातो अत्यरिष्यत पश्चाद्धूमिमतो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तो अस्यासीदाज्ञं ग्रीष्म इद्मश्चरद्दिभिः सप्तास्यासन् परितयः त्रिसप्तसमिदकृताः देवा यज्ञं तन्वानाः अवध्नन् पुरुषं पशुं तं यज्ञं बलिर्हिषिक्रोक्षन् पुरुषज्ञातमग्रतः तेन देवा अयजन्ता साध्यार्षयश्च ये तस्माद्यज्ञातर्बहुतः संवृतं वृषदाख्यं पशुं गुंसाङ्गुं चक्रये वायव्यान् आरण्यान् ग्राम्याश्रये तस्माद्यज्ञातर्बहुतः ऋजस्तावानि जग्निरे चन्द्राङ्गं जग्निरे तस्मात् यजुस्तस्मादजायत तस्मादश्वाजायन्त एके चोभयादतः गावो हजग्निरे तस्मात् तस्माज्ञाता वजावयः यत्पुरुषं यदधुः कटिदाव्याकल्पयन् मुखं किमस्य कौ बाहो काहो रूपादा उच्यते ब्राह्मणोऽस्य मुखमासीत् बाहो राजन्यकृतः पूरुदतस्य यद्वैश्यः अज्ञातं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुषो सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुराजायत नाभ्या आसीदन्तरिक्षं श्रीष्णोर्द्यौस्यमवर्धतात् पद्म्यां भूमिर्दिशश्रोत्रात् तथा लोकागम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारेः सर्वाणि रूपाणि चित्यधीरः नामानि कृत्वा विपदायदास्ते दाता परस्ताद्यमुदजहार चक्रप्रविद्वान् प्रतिदश्चतस्रः तमेवं विद्वानमृतैः भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्ति देवाः तानि धर्माणि प्रथमान्यासन् ते अनाकं महिमानसकन्ते यत्र पूर्वे साध्यासन्ति देवाः अभ्यस्तम्भूतः पृथिवीरसा च विश्वकर्मणः समवर्ततानि तस्यत्पश्चाविदधद्रूपमेति तत्पुरुषस्य विश्वमादानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृतैः भवति नान्यः पन्था विद्यते गयाय प्रजापतिश्चरगर्भे अन्तः अजायमानो बहुधा तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यो आतपतिः यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मणे ऋजब्राह्मज्ञानयन्तः देवा अग्रे तद्ध्रुवम् यस्त्वैव ब्राह्मण
मनिशान अमुं मनिशान सर्वं मनिशान ॐ हरिः ॐ सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवम् अक्षरं परमं पदं विश्वतः परमा नित्यं विश्वं नारायणं हरिं विश्वमेवेदं पुरुषस्तदिश्वमुपजीवति पतिं विश्वस्याग्नेशरकं शाश्वतकं शिवमच्युतं नारायणमहाज्ञेयं विश्वात्मानं परायणं नारायणपरो ब्रह्मा तत्त्वं नारायणपरः नारायणपरो ज्योतिरात्मा नारायणपरः नारायणपरो ध्याता ध्यानं नारायणपरः यस्य चिन्तकतः सर्वा दृश्यते ये श्रियते वा अन्तर्बहिस्ततः सर्वं व्याप्य नारायणस्थितः अनन्तमटयं कविगं समुद्रेन्तं विश्वशम्भुवं पद्मकोशं प्रतीकाशं हृदयं ताप्यधूकम् अतो निश्यामितश्चान्तेनाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततकं शिलाभिस्तूलं वस्याकोशसन्निभं तस्यान्तेषु शरणं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानद्विर्विश्वाच्यर्विश्वतोमुखः सोऽग्रभुग्यभजन्तिष्ठन्नाहारत्मजरकविः तीर्यगुड्वामदशायीरश्मयत्सत्यसन्तरा सन्तापयन्ति तं देहम् आपादत्तलमस्तकः तस्य मध्येव निश्चिक्का अणीज्योद्वा व्यवस्थितः नीलातो यतमध्यस्वादिद्युल्लेखेव भास्वर नीवारसूगपन्तन्मे पीता आभास्यस्तडपमा तस्या आशिखाया मध्ये परमा आत्मा व्यवस्थितः स ब्रह्मस्थ शिवस्कारे तेन्द्रस्वक्षर परमस्वराट् ऋतकं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गळम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः ॐ योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा आपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वा आपामायतनम् आयतनवान् भवति योरग्नेरायतनं वेद आयतनवान् भवति अपो वा अग्नेरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वा आपामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति अपो वै वायोरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति असौ वै तपन्नपमायतनम् आयतनवान् भवति यो मुच्यतपत आयतनं वेद आयतनवान् भवति असौ वै अंयुश्चतपत आयतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वा आपामायतनम् आयतनवान् भवति यश्चन्द्रमसस्यायतनं वेद आयतनवान् भवति अपो वै चन्द्रमसस्यायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा आपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति अपो वै नक्षत्राणामायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा आपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति अपो वै पर्जन्यस्यायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरा वा आपामायतनम् आयतनवान् भवति यत्संवत्सरस्यायतनं वेद आयतनवान् भवति अपो वै संवत्सरस्यायतनम् आयतनवान् भवति एवं वेद योमुच्यनामं प्रतिष्ठितं वेद प्रत्यये प्रतिष्ठते किं तद्विष्णोद्बलमाहुः का दीप्ति किं विरपरायणम् एको युद्धार्य देवः रेजति रोदसे उभे वाताद्विष्णोद्बलमाहुः अक्षरादीप्तिरुच्यते त्रिपदोद्धारय देवः यद्विष्णो परमं पदं यद्विष्णो
यद्विष्णुरेकमुत्तमम् ॐ राजाधिराजाय प्रसज्ञसाहिने नमो वैश्रवणाय कूर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वैश्रवणो ददातु कुबेराय वैश्रवणाय महाराजाय नमः ॐ तद्ब्रह्म ॐ त्वदायुः ॐ तदात्मा ॐ तत्सर्वम् ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरुषो नमः अन्तर्बहिस्रभूतेषु गुहानां विश्वमूर्तिषु त्रं यज्ञस्त्वं विषट्टत्वं मिन्द्रस्त्वं रुद्रस्त्वं विष्णुत्वं ब्रह्मस्त्वं प्रजापतिः ॐ त्वां तदाप आपो ज्योतिरसो अमृतं ब्रह्मा भूर्भुवस्वरो ॐ नमामि नारायण पादपङ्कजं करोमि नारायण पूजनं सदा वदामि नारायण नाम निर्मलं स्मरामि नारायण त्वयं श्रीनाथ नारायण वासुदेवा श्रीवत्सप्रिय चक्रपाणे श्रीपद्मनाभाक्षरवैकटभारे श्रीनाथमाक्षरे मुरारे अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेति गोविंद आदौ देवकी निर्वशं गोपी गृहवर्धनं माया पुत्रजीवितापहरणं गोवर्धनोद्धारणं कं सच्चेदन कौरवादिहरणं कुन्ती सुधापालनम् एतद्भागवतनामठं श्रीकृष्णलीलामृतम् ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् ॐ तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नो षण्मुखः प्रचोदयात् ॐ वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्मन् प्रचोदयात् ॐ विघ्नेश्वराय विद्महे वासुदेवाय धीमहि ॐ विष्णुदेवाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो नारायण प्रचोदयात् ॐ वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंस प्रचोदयात् ॐ वज्रसखाय विद्महे तीक्ष्णदंष्ट्राय धीमहि तन्नो नरसिंह प्रचोदयात् ॐ दशरथ्याय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात् ॐ दशरथ्याय विद्महे उर्मिलाप्रियाय धीमहि तन्नो लक्ष्मण प्रचोदयात् ॐ मञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो हनुमन्मारुति प्रचोदयात् ॐ जामदग्नाय विद्महे महावीराय धीमहि तन्नो परशुराम प्रचोदयात् ॐ गोपालाय विद्महे गोपीजनवल्लभाय धीमहि तन्नो गोपाल प्रचोदयात् ॐ वेङ्कटेश्वराय विद्महे श्रीमन्नाथाय धीमहि तन्नो श्रीश प्रचोदयात् ॐ वैश्वनराय विद्महे हीलालीलाय धीमहि तन्नो अग्नि प्रचोदयात् ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नो सूर्य प्रचोदयात् ॐ तत्पुरुषाय विद्महे स्वर्णपक्षाय धीमहि तन्नो गरुड प्रचोदयात् ॐ क्षीरपुत्राय विद्महे अमृततत्त्व ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नो सूर्य प्रचोदयात् ॐ क्षीरपुत्राय विद्महे अमृतत्वाय धीमहि तन्नो चन्द्र प्रचोदयात् ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो शिव प्रचोदयात् ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् ॐ नमो नारायणाय
ओम यत्र यागवदानमाञ्चरणपक्षालनं भोजन तत्सेवापितरेवार्चनविधे सत्यं गवां पालनं नान्यानामपि तग्रहो न कलर्षिता रूपा प्रिया दृष्टा प्रहाहरिवसामि कमला तस्मिन् गृहे ईश्वरः ओम मुक्तानिद्रुमहेमनीलधवलच्छाये मुखे स्त्रीक्षणैः युक्ताविन्दनिबद्धरत्नलुटां तत्त्वार्थवर्णात्मे ओम गायत्रीं वरदा भयज्ञगणा शुभ्रं कपालं गदां शङ्खं चक्रमदारविन्दयुगलं हस्तैर्वहन्तीं भजे ओम भूर्भुवस्सुवः तत्सवितुवरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् திருகாலே வந்துன்னை ஜெயவேத்து உன் புத்தம் ஐயடியே புத்தும் குரல் கேளாய் எத்தும் ஐநுண்ணம் குலத்தினில் பிறந்தோ நீ குத்தேவள் எங்களை கொள்ளாமல் போகாது இட்டை பறை கொள்வார் என்று கான் கோவிந்தா இத்தைக்கும் ஏழேறு பிறவிக்கும் முந்தனோடு புத்தோமையாவும் உனகே நாமாச் செய்வோம் மத்தை நம் காமங்கள் மாத்தேர் உரும்பாவாய் அங்கக்கடல் கடைந்த மாதவனை கேசவனை அங்கக்கடல் கடைந்த மாதவனை கேசவனை எங்கள் திருமுகத்து செய்யலையா சென்றேஞ்சி எங்கள் திருமுகத்து செய்யலையார் சென்றேந்தி அங்கப்பறை கொண்ட வார்த்தை அணிபதுவை அங்கப்பறை கொண்ட வார்த்தை அணிபதுவை ஐங்கமத தண்ணறியல் பட்டர் பிரான் கோதை சொன்னார் ஐங்கமத தண்ணறியல் பட்டர் பிரான் கோதை சொன்னார் எங்கட்டமிழ் மாலை முப்பதுந்தப்பாமே எங்கட்டமிழ் மாலை முப்பதுந்தப்பாமே இங்கு இப்பரிசுரைப்பார் இரண்டு மால்வரைத்தோள் இங்கு இப்பரிசுரைப்பார் இரண்டு மால்வரைத்தோள் எங்கன் திருமகத்து செல்வதனவாளாள் எங்கும் திருவருள் வெத்து இரும்ப வரும்பாவாய் எங்கும் திருவருள் வெத்து இரும்ப வரும்பாவாய் கற்பூரம் மார்கழி மாசத்திலே திருப்பலாண்டார்த்தி கொடுக்க மாட்டோம் இது சங்கராந்தி व्याख्यामुद्रां करसरजे पुस्तकं शङ्खचक्रे बिभ्रत् भिन्नस्फटिकरुचिरे पुण्डरीके दिषण्णः आन्दानश्रीः अमृतविशदयं शुभिक्लामयन्मामावित् भूयातनगमहिमां मानसे वागदीशः वागर्तसिद्धेतोः प्रतिक्रियसत्यमक्त्या कवितार्किकशरणामिकटनाथनिर्चितामेतां कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः अखिलाण्डकोटिब्रह्माण्डनायक जय श्रीलक्ष्मी अलमेरमङ्गातमित श्री श्रीनिवासः जय श्रीलक्ष्मी पद्मादीतमित श्री वेङ्कटेश्वरः जय श्रीधान्यलक्ष्मी समेत श्रीलक्ष्मीस्तरणस्वामिने नमः ओं जय श्री वैनतेयाय नमः ओं जय श्री विघ्नेश्वराय नमः अखिलाण्डकोटिब्रह्माण्डनायकं जय श्रीलक्ष्मी अलमेरमङ्गातमित श्री श्रीनिवासः कर्पूरमङ्गलराजनं समर्पयामि वैशाली सर्वदेश देशाकालेषु अज्ञातपराक्रमा रामानुजारि दिव्याज्ञा वर्ततामभिवर्ततां रामानुजारि दिव्याज्ञा प्रतिवासरमुज्ज्वला दिगन्तव्यापिनी भूयात् साहि लोकहितैषिणी श्रीमान् श्रीरङ्गश्रियम् अनुभद्रमामनिधनं संवर्धय श्रीमान् श्रीरङ्गश्रियम् अनुभद्रमामनिधनं संवर्धय नमः श्रीशैलजनाथाय कुन्तीनगरजन्मने प्रसादलब्धपरमप्राप्यै कैङ्कर्यशालिने श्रीशैलजदया पात्रं दैवत्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं रामानुजदया पात्रं दैवत्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं ஆழிதிருவாய் மலைப்பிழை மாதகவாழ்வா வாழும் மனவான மாமுனியன் வாணியவன் ஆரந்திருவாய் மணிப்பருளை மாநிலத்தோர் சேரும்படி இறைக்கும் சேர் செய்யத்தாமரை தாண்டை வாயே சேரினாபிதிரனாபிவாயே தீமாக்கம் புரிநூறும் வாயே சுந்தர திருத்தோணை வாயை ஐயும் ஏந்திய முக்கோலும் வாழியை அணியில் கருணை பொங்கிய கண்ணினை வாழியை பொய் இல்லாத வாழ மணவாள மாமுனியன்
கருணை பொங்கிய கண்ணினை வாழியே கருணை பொங்கிய கண்ணினை வாழியே குயில்லாத சுந்தி வாழும் புகழும் வாழும் வாழியே ஆடியார் திருவாள் வாழ் கடவோபந்தம் தமிழோள் வாழ்கை கடல் சொல்லியந்த நலகம் வாழ் மணவாள மாமனியை நுழைத்தாண்டிரம் சிவதே ரம்யதா மாத்ருமணீந்திராய மகாத்மனே ஸ்ரீரங்கவாசனே மூயாத் நித்யஸ்ரீ நித்யமங்கலம் ஓம் சமஸ்த பரிவாராய சர்வதீங்காய சிவதே லக்ஷ்மீ நாராயணாய நமः अशोक जी whoever is there in the starting na Swami అందులో ఒక్క ఉంది The Bluetooth device is ready to pair. தேங்காய்க்கா అవును సరే இங்கே நான் பார்த்தேன் కొంచెం తులసి So he said, then Anand's brother-in-law, Anand's sister, they were they wholeheartedly gave their home at Bardubai, and that is how we started 2019, 3rd and 4th. Okay, then it was not expected. He called me again, but then we did lots. We did around 2-3 Akhanda Parayans after that. Then around the end he called me. We want to do it again on the 2nd and 3rd in Abhimanyu's house. So after that, this was most unexpected, and coincidentally the date is always getting preponed one day. When this one took place, what you call Kalyanam, I just told him, why don't we do Akhanda Parayan? He just did not think a second. He said, go ahead. And that's how it happened. He came. 4th day after the Kalyanam was over, they brought the Vigrahams, and don't call a Vigraham an idol. Vigraham is something that is having life. Idol doesn't have life. So, have you brought the idols? He is wrong. Have you brought the Vigrahams? He is right. Because there is no word for Vigraham in English. So, then in this COVID time also, we have done successfully. The house has been sprayed with camphor powder regularly, because the minute you enter, you can smell camphor. So, and I thank Ashok ji, Nagaraj garu, and Nagaraj, then night chanters, Nagaraj garu and unbelievable. Salute you people. And where is the other person? Ramesh garu. They stood by us at night. Without them, this would not have been possible. yes Would not have been possible. How many? 60 chants you people did? we people 4 people there Yeah, 60 chances. 60 chants. Around. Anand, yeah in the morning, he came. He was here for almost 8 hours. without taking anything Without taking anything. Sir, I don't know whether to praise each other. It is what we are best to do this puja here. So we are correct correct No, even though every person matters, and normally Raju Garu is always one step ahead when it comes to this, but this time he has been on the lower end. Sudhakar Garu, he keeps coming whenever the puja happens, and Kannan,
They are back office staff. In fact, they are more important. They're very Any important. for any event, Because back supporting without most Madapalli, nothing happens. Tirupati, all pujas are over. If Madipalli doesn't work, you won't get the laddu or prasadam every day, Pongal. So, Mani, Priya, Uma Garu, Nagaraj Garu, because I told them yesterday night. And this morning they were ready. And I was a bit worried this morning because I was alone. And what I did, not to be alone, I kept the only Sasanam part of MS Lakshmi. Then he said, why didn't you call me? I said, you people are sleeping. I clearly told him, like, if anybody is leaving, let me know, I'll come in the morning. But I didn't want to disturb. He called you after you people left, he informed me. So immediately I picked up. In 40 minutes they came. And everyone, literally everyone who are here and who are not here. People, there are a lot of people who have supported us from back. For example, Sirisha, who has done Kalyanotsavam, she has given Chandan, Haldi, that is Manjal, and a lot of other stuff. So there are people who have supported us from back, which is just unbelievable. And again, thank Parimal Store for having sent the flowers to Gisais. Normally we have to go and pick it up. But again, Rajan, if you are hearing, I don't want this kind of flowers next time. We had to put a lot of other flowers on that. Orchids are not allowed for Sriman Narayana. Yeah. But lily is there, that's why we, the only orchid we would not have touched it. So, but wonderful job done by all the Perumal, this one, Ayyappa, Krishna, then Bharat, Talaiva, Chola, then Rajan, and Perumal himself. He has been a great help because over a period of time I have been I've been talking to them, and it's really, really great. They don't ask for money. When we after 3-4 days when we give, they'll take it. So that's again a boon. So everybody who has been here, and we miss Ramesh Reddy Garu. Yeah, he's busy taking some classes. So Yeah, he does online he classes. takes online classes for people who are Plus giving 1 and plus 2 open standard entrances. people. Only a No, GN. plus 1 and 2 math classes. Pragna presently it's on hold because of this COVID situation. So he is a teacher. He is a hi-fi teacher. He's not a normal teacher. And this kid, this kid, Diamond. she is unbelievable. Light came Let's show because Manu. of you. Yeah. Hi Manu. And the That's your. where was this kid is always full of life. He makes everybody play. All the chantings are Payal Saunders were most supporting. It was a back end rhythm. Girl. And what's her name? Vaishali. Vaishali alla. Adu Sanvika. Sanvika. She is very obedient. The minute you call, she'll come. She also did night out, and till I told her to go and sleep, she did not sleep. Namaskaram Bettu. Jai Sriman Narayana. Chappu Jai Sri Ram. Jai Sriman. Very good. This is Vaishali. So that's what. Starting from a kid to the eldest person, everybody supported. And Anand, you want to tell anything? That's it. We are all blessed. Yeah, we are blessed to do it. Started a new year. No matter it's not ours, but still, as we are forced to use this calendar year. So started in a new good way. So let's continue the same. Sorry, I'm not opposing the New Year fest. No, we are not. We have our own New Years. So, but we are forced to use this as we are officially tools everywhere. This calendar year has to be used. And one more thing, this is not Christian calendar year. This is Gregorian.
Gregorian. Yeah, Not ours. not ours. Not ours. Not ours. Not Ours come on the end of March, first week of April. Then Tamil New Year day is fixed 13th and leap year 14th. So that is that doesn't change. So No matter whether we it wish is New a- Year on that day only. No matter. Otherwise, I wish New Year, happy what it is, 2021. As we started the year of 2021, whatever the hurdles or the drawbacks everybody had gone through because of this COVID situation. So hopefully we'll pray the Lord to see that we all overcome it and settle into normal life again. Especially the flight should start back so that we can go back to our home country. It's been long. எல்லாரும் தொடங்கு. Thank you. This is going to the first deviation that Ashok ji or me or anybody. If anybody is going, tell Ashok ji and take it. If anybody going to Chennai, you have Parthasarathi temple there. That is the deviation. I know that. If you are going to Madurai, around Madurai you have Master. If you are going to Thiruvananthapuram, there is a deviation. Because dollar